नमस्काराः मित्राणि। सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे सर्वेषां स्वागतमस्ति। विगते पाठे ष्टभि स्कभि प्रतिबन्धे इति धातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। अद्य ततोग्रे जभि जृभि गात्रविनामे इत्यारभ्य धातुरूपाणि उच्यन्ते। तत्र प्रथमः जभि अयं धातुः ईदित् वर्तते। दीर्घः ईकारः इत्संज्ञकः। अत्र ईदित्वस्य फलं श्वेदितो निष्ठायाम् इति। निष्ठायां गणनिषेधः। अपरः जृभि धातुः इदित् वर्तते। अत्र ह्रस्वः अकारः इत् अस्ति। इदित्वस्य फलं जानन्त्येव, इदितो नुम् धातोः इति नुमागमः। प्रथमं जभ धातोः रूपाणि वक्तव्यानि। जभ धातोः वर्तमाने लट् इति लटि लकारे लटः स्थाने आत्मनेपदे प्रथम पुरुषैकवचने तादेशे कर्तरि शप् इति शपि जभ अ त प्रत्ययस्य अकारस्य टित आत्मनेपदानां तेरे इति एकारादेशे जभ अ थे। अत्र अकारः वर्तते अच्। तस्मिन् परे जभ धातोः नुमागमो भवति। नुमागमार्थं सूत्रमस्ति रधि जभो रचि। एतयोर् नुमागमः स्यात् अचि। अत्र सूत्रे रधि जभोः इति एकं पदं, षष्ठी द्विवचनान्तम्, अचि इति द्वितीयं पदं। नुम् इति अनुवर्तते इदितो नुम् धातोः इति सूत्रात्। अतः सूत्रस्य अर्थो भवति रधि जभोः धात्वोः अचि परे नुमागमो भवति। इदितस्तु इदितो नुम् धातोः इति सूत्रेण अनैमित्तिकः नुमागमः। तत्र किमपि निमित्तं न भवति। धातुः इदित् अस्ति तर्हि इदितो नुम् धातोः इति नुमागमो भवति। अत्र अच् अस्ति नुमागमस्य निमित्तम्। अचि परे एव जभ धातोः रध धातोश्च नुमागमो भवति। अत्र जभ धातुः अस्ति जभि गात्र विनामे इति। गात्र विनामो नाम हिंदी भाषायां जम्हाई इत्युच्यते। यदा निद्रा प्रबलतया जनं बाधते तदा बारंबारं मुख विवारो भवति। तदेव जम्हाई इति शब्देन उच्यते। स एव गात्र विनामः। गात्रस्य मुखस्य विनामः विवारः विकासः। तो जब धातोः अचि परे नुमागमो भवति। अत्र अच वर्तते शपः अकारः। तस्मिन् परे धातोः नुमागमः। नुम् मित्वात् अन्त्यात् अचः परो भवति। जब इत्यत्र अच वर्तते जकारोत्तरवर्ती अकारः। स एव आदि स एव मध्यः स एव अन्त्यः। अकाराणां मध्ये अचां मध्ये यः अन्त्यः। वर्णानां मध्ये तु जकारः आदिः भकारः अन्त्यः अकारः मध्यः। किन्तु अचां मध्ये अन्त्यः अच् स एव अकारः स एव आदिः स एव अन्त्यः। अचां मध्ये यः अन्त्यः अकारः तस्मात् परः अर्थात् भकारात् पूर्वो नुम् भवति। नुमि नकारः अवशिष्यते। तर्हि रूपं किं जातं? जन् भ। नकारस्य नश्चापदान्तस्य झलि इति अनुस्वारः। अनुस्वारस्य हि परसवर्णः इति परसवर्णः मकारः। मकारस्य सवर्णः नकारस्य अनुस्वारस्य स्थाने
अनुनासिकः मकारो भवति तर्हि धातुः जातः जम्भ अग्रे वर्तते शपः अकारः अग्रे वर्तते प्रत्ययः रूपं जातं जम्भते एवमेव लटि रूपाणि भवन्ति जम्भते जम्भेते जम्भन्ते जम्भसे जम्भेते जम्भद्वे जम्भे जम्भावहे जम्भामहे लिटि जब धातु हो लिटि लकारे लिटः स्थाने प्रथम पुरुषैक वचने तादेशे तस्य स्थाने एषादेशे धातोर द्वित्वे जब जब हलादिशेषे जब अग्रे वर्तते एकारः वर्तते अच तस्मिन् परे धातोर नुमागमो भवति नुमि कृते जम्भ इति रूपं जातं जजम्भे सम्मेलने जजम्भे एवमेव लिटि सर्वेषु प्रत्ययेषु आदिः अच वर्तते द्विवचने आताम् अस्ति आदिः आकारः बहुवचने झ प्रत्ययस्य इरेच आदेशो वर्तते तत्रापि अच इकारः मध्यम पुरुषैक वचने थासः से भवति तस्य बलादित्वात् आर्धातुकत्वात् इडागमो भवति तर्हि इसे इति रूपं भवति तत्र इकारः अच अस्ति द्विवचने आथामः आकारः अच अस्ति बहुवचने ध्वं प्रत्ययस्य इडागमो भवति इकारः भवति अच उत्तम पुरुषैक वचने किं भवति उत्तम पुरुषैक वचने आत्मनेपदे प्रत्ययः अस्ति इकारः तस्य एत्वं भवति एत्वे कृते ए इति रूपं भवति तसः अच वर्तते एवं द्विवचने बहुवचने च वहेह महेह इडागमे इकारः अच भवति सर्वेषु प्रत्ययेषु आदिः अच वर्तते अतः सर्वत्र धातोर नुम भवति तर्हि लिटि रूपाणि भवन्ति जजम्भे जजम्भाते जजम्भिरे जजम्भिषे जजम्भाते जजम्भिद्वे जजम्भे जजम्भिवहे जजम्भिमहे एवं लुटि अपि तासः इडागमो भवति सः अच वर्तते तस्मिन् परेपि नुमागमो भवति लुटि रूपाणि भवन्ति जम्भिता जम्भितारौ जम्भितारः जम्भितासे जम्भितासाते जम्भिताद्वे जम्भिताहे जम्भितास्महे जम्भितास्महे एवमेव लृटि स्यस्य इडागमे अचिपरे नुमागमे रूपाणि भवन्ति जम्भिष्यते जम्भिष्येते जम्भिष्यन्ते जम्भिष्यसे जम्भिष्येते जम्भिष्यद्वे जम्भिष्ये जम्भिष्यावहे जम्भिष्यामहे अग्रे लोटि लकारे शपि परे नुम भवति जम्भतां जम्भेतां जम्भन्तां जम्भस्व जम्भेतां जम्भध्वं जम्भै जम्भावहै जम्भामहै लङि अपि शपि परे भवति नुमागमः लङि रूपाणि भवन्ति अजम्भत अजम्भेतां अजम्भन्त अजम्भथाः अजम्भेतां अजम्भध्वं अजम्भे अजम्भावहि अजम्भामहि विधिलिंगी जम्भेत जम्भेयातां जम्भेरन् जम्भेथाः जम्भेयातां जम्भेध्वं जम्भेय जम्भेवहि जम्भेमहि आशीर्लिंगी जम्भिशिष्ट जम्भिषीयास्तां जम्भिषीरन् जम्भिशिष्ठाः जम्भिषीयास्तां जम्भिषीध्वं जम्भिषीय जम्भिषीवहि जम्भिषीमहि लुङि अजम्भिष्ट अजम्भिषातां अजम्भिषत अजम्भिष्ठाः अजम्भिषातां अजम्भिध्वं अजम्भिध्वं अजम्भिषि अजम्भिष्वहि अजम्भिष्महि लृङि अजम्भिष्यत अजम्भिष्येतां अजम्भिष्यन्त अजम्भिष्यथाः अजम्भिष्येतां अजम्भिष्यध्वं अजम्भिष्ये अजम्भिष्यावहि अजम्भिष्यामहि अपरः यः जृभि धातुः स तु इदित् वर्तते इदित्वात् तस्य इदितो नुम् धातुः इति नुमागमे कृते
जृम्भ धातुः वर्तते तस्य रूपाणि लटि जृम्भते, लिटि जृम्भे, लुटि जृम्भिता, लिटि जृम्भिष्यते, लोटि जृम्भतां, लङि अजृम्भत, विधिलिंगि जृम्भेत, आशीर्लिंगि जृम्भिशिष्ट, लुङि अजृम्भिष्ट, लिङि अजृम्भिष्यत। रदि झबो रचि अस्य अर्थः कृतः एव एतयोर्नुमागमः स्यात् अचि जम्भते जजम्भे जम्भिता अजम्भिष्ट इति जभ धातोः रूपाणि उक्तानि अग्रे जृम्भते जजृम्भे इति जृम्भ धातुः। शल्भ कत्थने, कत्थनं प्रशंसा श्लाघा, तत्र वर्तते अयं धातुः अस्य रूपाणि लटि शल्भते, लिटि शशल्भे, लुटि शल्भिता, दृटि शल्भिष्यते, लोटि शल्भतां, लङि अशल्भत, विधिलिंगि शल्भेत, आशीर्लिंगि शल्भिशिष्ट, लुङि अशल्भिष्ट, लृङि अशल्भिष्यत। अग्रे वल्भ भोजने, वल्भ धातु वर्तते भोजने अर्थे, अस्य रूपाणि लटि वल्भते, लिटि ववल्भे, लुटि वल्भिता, लिटि वल्भिष्यते, लोटि वल्भतां, लङि अवल्भत, विधिलिंगि वल्भेत, आशीर्लिंगि वल्भिशिष्ट, लुङि अवल्भिष्ट, लृङि अवल्भिष्यत। दन्त्योष्ठ्यादि, अस्य आदि वकार, दन्त्योष्ठो, दन्त्योष्ठो वर्णो वर्तते, वकारस्य दन्तोष्ठम। बवल्वे लिटि रूपम् उक्तम्। गल्भ धार्ष्ट्ये धृष्टतायां, गल्भ धातुः रूपाणि लटि गल्भते, लिटि जगल्भे, लुटि गल्भिता, लिटि गल्भिष्यते, लोटि गल्भतां, लङि अगल्भत, विधिलिंगि गल्भेत, लङि नोक्तम्, लङि अगल्भत, विधिलिंगि गल्भेत, आशीर्लिंगि गल्भिशिष्ट, लुङि अगल्भिष्ट, लृङि अगल्भिष्यत। प्रगल्भ शब्द अस्मादेव धातुः सिद्धः, प्र इत्युपसर्ग पूर्वकः, लोके प्रयुज्यते प्रगल्भः अस्ति अयम्। व्यवहारे श्रम्भु स्रम्भु प्रमादे, उभौ धातु प्रमादे वर्तेते। प्रथमः तालव्यादिः, द्वितीयः दन्त्यादिः, उभयोः धातुः रूपाणि। प्रथमं श्रम्भ धातुः लटि श्रम्भते, लिटि शश्रम्भे, लुटि श्रम्भिता, लिटि श्रम्भिष्यते, लोटि श्रम्भतां, लङि अश्रम्भत, विधिलिंगि श्रम्भेत, आशीर्लिंगि श्रम्भिशिष्ट, लुङि अश्रम्भिष्ट, लृङि अश्रम्भिष्यत। द्वितीयः दन्त्यादिः वर्तते, तस्य रूपाणि लटि श्रम्भते, लिटि सश्रम्भे, लुटि श्रम्भिता, लिटि श्रम्भिष्यते, लोटि श्रम्भतां, लङि अश्रम्भत, विधिलिंगि श्रम्भेत, आशीर्लिंगि श्रम्भिशिष्ट, लुङि अश्रम्भिष्ट, लृङि अश्रम्भिष्यत। श्रम्भते श्रम्भते इति एकैकं रूपं द्वयोः धातुओः उक्तमस्ति। अग्रे वर्तते ष्टुभु स्तम्भे, स्तम्भे अर्थे स्तम्भने अर्थे ष्टुभु उदित धातुः वर्तते। उदित्वम् इति विकल्पार्थम् उदितो वा। अयं श्रोपदेशः वर्तते, धात्वादेः शः सः मूर्धन्यस्य स्थाने दन्त्यादेशो भवति। मूर्धन्य शकार निवृत्तौ ष्टुत्वस्य निवृत्तिर्भवति। टकारः तकारस्य स्थाने ष्टुत्वेन जातः अस्ति, यदा
मूर्धन्य शकारस्य दन्त्यादेशो भवति तदा ष्टुत्वस्यापि निवृत्तिर्भवति। अतः धातुः भवति स्तुभ। स्तुभ धातोः लटि रूपं स्तोभते। लटि तादेशे शपि प्रत्ययस्य एत्वे स्तुभ धातोः उपधायाः गुणे स्तोभ अते सम्मिलने स्तोभते। स्तोभते स्तोभेते स्तोभन्ते स्तोभसे स्तोभेते स्तोभद्वे स्तोभे स्तोभावहे स्तोभामहे। लुटी स्तोभिता हाँ दृष्टि लिटि रूपाणि वक्तव्यानि लटः रूपाणि उक्तानि लिटि। लिटि लकारे स्तुभ धातोः लिटि लिटः स्थाने प्रथम पुरुषैक वचने तादेशे तस्य स्थाने एषादेशे स्तुभ ए धातोर्द्वित्वे स्तुभ स्तुभ ए पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषं बाधित्वा शरपूर्वाः खयः इत्यनेन तकारः शिष्यते आदिः शकारः लुप्यते। तर्हि रूपं भवति तु स्तुभ ए तु इति अभ्यासे यः उकारः सः इण् वर्तते तस्मात् परः यः आदेशरूपः स्तुभ धातोः सकारः तस्य मूर्धन्यादेशो भवति। मूर्धन्ये शकारे तत्सन्नियोगे तकारस्य ष्टुत्वं शकारो भवति एवं रूपं भवति तुष्टुभे। अग्रे तुष्टुभाते तुष्टुभिरे तुष्टुभिषे तुष्टुभाते तुष्टुभिद्वे तुष्टुभे तुष्टुभिवहे तुष्टुभिमहे। लुटि स्तोभिता दृटि स्तोभिष्यते लोटि स्तोभताम लङि अस्तोभता विधिलिंगि स्तोभेत आशीर्लिंगि स्तोभिशिष्ट लुङि अस्तोभिष्ट लिंगि अस्तोभिष्यत। स्तोभते लटः रूपम् उक्तम् विष्टोभते स्तोभते इत्यत्र वि इत्यादि एण्णन्तोपसर्गयोगे धातोः सकारस्य षत्वं भवति। सूत्रं वदन्तु षत्वविधानार्थम् उपसर्गस्थात् निमित्तात् परस्य तेषां धातूनां सकारस्य षत्वं भवति। सूत्रं न स्मर्यते उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति अयमेव धातुः वर्तते। स्तोभति स्था सेनय सेदसित् संज्ञ संज्ञाम्। उपसर्गात् सुनोति इत्यादि सूत्रेण उपसर्गस्थं निमित्तं वर्तते वि इत्यत्र इण् इकारः तस्मात् परः यः स्तुभ धातोः सकारः तस्य भवति मूर्धन्यादेशः तद्योगे तकारस्य ष्टुत्वं तर्हि रूपं भवति विष्टोभते निष्टोभते अनुष्टोभते अधिष्टोभते विष्टोभते। अग्रे तुष्टुभे लिटि तत्र उक्तमेव अभ्यासे यः इण् उकारः तस्मात् परस्य धातुः सकारस्य आदेश प्रत्यययोः इति तत्त्वं भवति। व्यष्टोभिष्टा लुङि स्तुभ धातुः रूपम् अस्ति अस्तोभिष्ट तत्र वि इति उपसर्गयोगे वि अस्तोभिष्ट अत्र वि इति उपसर्गस्थात् निमित्तात् इणः परः अकारः वर्तते। सकारस्य इणः इकारस्य च मध्ये व्यवधानभूतः अकारः अस्ति। तद् व्यवधानेपि षत्वविधानार्थं सूत्रम् अस्ति। तत् सूत्रं किं वदन्तु? अण्व्यवाये केन सूत्रेण षत्वं भवति? सूत्रं न स्मरन्ति भवन्तः। प्राक् शीताद् अण्व्यवायेपि शीतात् प्राक् सेव सित इति सूत्रे शीत शब्दात् प्राक् यः सेव धातुः तस्मात् प्राक् प्राक् ये धातवः सन्ति
सुनोति सुबति इत्याद्यारभ्य सुनोति में आरभ्य शेव धातु पर्यन्तं यावन्तः धातवः उक्ताः तेषां धातूनां सकारस्य अड् व्यवधाने सत्यपि मूर्धन्यादेशो भवति। तत्र शितात् प्राक् धातुः वर्तते स्तुव धातुः तस्य वि इति उपसर्गात् परस्य लुङि अडागम व्यवधानेपि भवति षत्वम् तकारस्य ष्टुत्वं तर्हि रूपं भवति वि अष्टोभिष्ट यणि कृते व्यष्टोभिष्ट। अत्रैव भवतु पाठविरामः।